अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीलद सङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढा ध्यायेज्वालाद्यमालिनीम् अग्निज्ज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरदसङ्काशां नीलकेशीं तनूदरीम् खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजाम् नीलनीरद सङ्काशाम् नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजाम् नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनीम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीलदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीलदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीलदसङ्काशां नीलकेशीं तनूदरीम् खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजाम् नीलनीरदसङ्काशाम् नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनीम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजाम् नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनीम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरद सङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढाम् ध्याये ज्वालाद्यमालिनीम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनीम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरदसङ्काशां नीलकेशीं तनूदरीम् खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीलद नीलकेशीं तनूदरीम् खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनीम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजाम् नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनीम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरदसङ्काशां नीलकेशीं तनूदरीम् खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजाम् नीलनीरदसङ्काशाम् नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनीम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजाम् नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनीम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीलदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनीम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीलदसङ्काशां नीलकेशीं तनूदरीम् खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनी अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीलदसङ्काशाम् नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणाम् वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनीम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजाम् नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये